नित्याय च कुल्याय च स्वाहा। ओम नमः सक्रियाय च भेद्याय च स्वाहा। ओम नमः सकृत्याय च वाहसाय च स्वाहा। ओम नमः किगोषाय शयनाय च स्वाहा। ओम नमः कपत्तिने च पुष्पाय च स्वाहा। ओम नमः हिरण्याय च प्रत्याय च स्वाहा। ओम नमो दुर्गाय च गोष्ठ्याय च स्वाहा। ओम नमः स्तभ्याय च केशाय च स्वाहा। ओम नमो हृद्याय च निलेप्याय च स्वाहा। ओम नमः काट्याय च कमलेशाय च स्वाहा। ओम महाशक्त्याय च हृदयाय च स्वाहा। ओम नमः पाकुष्याय च रस्याय च स्वाहा। ओम नमो लोप्याय चोर्प्याय च स्वाहा। ओम नमः ऊर्ध्याय च सूर्याय च स्वाहा। ओम नमः पर्णाय च पर्णसदाय च स्वाहा। ओम नमो निर्माणाय च विघ्नदे च स्वाहा। ओम नमः खिदरे च प्रगतिरे च स्वाहा। ओम नमः इक्तृभ्यो धनुकृते च गौतमः स्वाहा। ओम नमो महाकेकेभ्यो देवानां हृदयेभ्यः स्वाहा। ओम नमो विचलकेभ्यो देवानां हृदयेभ्यः स्वाहा। ओम नमो विचलकेभ्यो देवानां हृदयेभ्यः स्वाहा। महानिरहतेभ्यः देवानां हृदयेभ्यः स्वाहा। ओम कालेन नमस्ते आसामिदानां मेघां वसोनां मेघां मोदनः किञ्चना भवता स्वाहा। ओम इमा रुद्राय तपसे कुर्दने क्षत्रीराय नमः हेमतीः तथा शमशक्तिपदे तत्पदे विष्णुपदे।